सर्वरोग शमनार्थ स्तोत्रम्। भूत प्रेत पिशाचाद्या यस्य स्मरण मात्रतः दुरादेव पलायन्ते तत्तात्रेयं नमामि तम। यन्नाम स्मरण दैन्यं पापं तापस्य नश्यति। वितिग्रहातिर्दु स्वप्नं दत्तात्रेयं नमामि तम। ददृक स्फोटक कुष्ठादि महामारी विशूचिका नश्यन्त्यन्येऽपि रोगाश्च दत्तात्रेयं नमामि तम। संगजादेश कालोत्था अपि सांक्रमिका गदा शाम्यन्ति यत्स्मरणतो दत्तात्रेयं नमामि तम। सर्पवृश्चिक दष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तम। त्रिविधोत्पात शमनं विधिधरारिष्टनाशनं यन्नाम वरुरमिनिघ्नं दत्तात्रेय नमामि तम। वैर्यादिकृत मंत्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देव बाधाश्च दत्तात्रेयं नमामि तम। यच्छिष्य स्मरणात् सद्यो गतनष्टादि लभ्यते य ईशः सर्वत्राता दत्तात्रेयं नमामि तम। जयलाभयशः कामदातुर्दत्यस्य या सवम् भोगमोक्षप्रदस्येमम् पठेद्दत्तप्रियो भवेत्। सर्वरोगशमनार्थस्तोत्रम् सम्पूर्णम्।